गोदास्तुति श्रीमान् वेङ्कटनाथार्यः कवितार्किकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदृश्याम् साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्यशरणः शरणं शरना प्रपद्ये वैदेशिकः श्रुतिगिरामपि भूयसीनां वर्णेषु मातिमहिमा नहिमादृशां ते इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः त्वत्प्रेयसः श्रवणयोरमृतायमानां तुल्यां त्वदीयमणिनूपुरषिञ्जितानां गोदे त्वमेव जननी त्वदभीष्टवार्हां वाचं प्रसन्नमधुरां मम संविधेयाः कृष्णान्वयेन दधतीं यमुनानुभावं सरस्वतीं ते गोदेविकस्वरधियां भवति कटाक्षात् वाचः स्फुरन्तिमकरन्दमुचः कवीनाम् अस्मादृशामपकृतौ चिरदीक्षितानाम् आह्नायदे देवि दयते यदसो मुकुन्दः तन्निश्चितं नियमितस्तव मौळिदाम्ना तन्त्री निनादमधुरैश्च गिरां निगुम्भैः शोणाधरेऽपि कुचयोरपितुङ्गभद्रा वाचां प्रवाहनिवहेऽपि सरस्वतीं त्वम् अप्राकृतैर्पि रपि रसेर्वि रजा स्वभावत गोदापि देवी कवि नर्मदासी वाल्मीकेत वाल्मीकत तो वसुधात्मनस्ते जातो बभो वสมुनि कवि सार्वभौम महा गोदेकि मदबितमिदं यदमि वक्त्रविन्दमकरन्दनिभः प्रबन्धाः भोक्तुं तव प्रियतमं भवतीव गोदे भक्तिं निजां प्रणय गृणन्तः गृणन्तः उच्छावचैर्विह्रहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयं गुरवस्त्वदीयाः मातः समुत्थितवतीं मधिविष्णुचित्तं विश्वोपजीव्यममृतं वचसा दुहानां तापच्छिदं हिमरुचेरिवमूर्तिमन्यां। मूर्तिमन्यां सन्तः पयोधि दुहितुः सहजां विदुस्त्वां तातस्तु ते मधुभिदः स्तुतिलेशवश्यात् कर्णामृतैः स्तुतिशतैरनवाप्तपूर्वं त्वन्मौळिगन्धसुभगामुपहृत्य मालां लेभे महत्तरपदानुगुणं प्रसादं दिग्दक्षिणामि प दिग्दक्षिणापि परिपक्त्रिमपुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् यत्रैवरङ्गपतिना बहुमानपूर्वं निद्रालुनापि नियतं निहिताः कटाक्षाः प्रायेण देवि भवति व्यपदेशयोगात् गोदावरी जगदिदम् पयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथीप्रभृतयोऽपि भवन्ति पुण्याः नागेशयः सुतनुपक्षिरतः कथं ते स्वयंवरपतिः पुरुषः पुराणः विधा समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरः सखीनाम् तद्भुक्त्यमाल्यसुरभीकृतचारुमौळेः हित्वा भुजान्तरगतामपि वैजयन्तीं पत्युस्तवेश्वरिमितः प्रतिघातलोला बर्हातपत्ररुचिमारचयन्ति भृङ्गाः आमोदवत्यपि सदा हृदयङ्गमापि रागान्वितापि ललितापि गुणोत्तरापि मौळिस्रजा तव भाजा, गोदे भवत्य धरिता खलु वै जयन्ती त्वन्मौळिदामनि विभो शिरसा गृहीते स्वच्छन्दकल्पितसपीतरसः प्रमोदाः मञ्जुस्वनामधुलिहोमद् विदधुः स्वयं ते स्वायं वरम् कम्पिमंगल तूर्य घोषम् विश्वायमा न रजसा कमले न नाभो वक्षस्थले चम कमलास्थन चंदने ना आमोदितोपि निगमेर्वि भोरंग्री युगमे धत्ते न ते न शिरसात वामाउली मालाम् चोड़ा मालामपि त्वदलकैरधिवास्य दत्तां प्रायेण रङ्गपतिरेश बिभर्ति गोदे सौभाग्यसम्पदभिषेकमहाधिकारं तुङ्गैरकृतिमगिरः यं सर्वगन्ध इति सादरमुद्वहन्ती आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीयकुटिलालकवासिताभिः धन्ये समस्तजगतां पितुरुत्तमाङ्गे त्वन्मौळिमाल्यभरसम्भरणेन भूयः इन्दीवरस्रजमिवादधति त्वदीयाः आके बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्ो नल्यपरीवृत्तिमीष्ट वाचा लि वसुरसिखा स्त्रिलोक न्यूनाधिककता दूर्वाद प्रतिम तवदेह कांत्या घोरोचना चियाुचेन्द्रिरा आसीदनु्झ्त शिखा कंठशोभम माङ्गल्यदं प्रणमतां मधुवैरिगात्रम् अर्च्यं समर्च्य नियमैनिगमप्रसूनैः नाथं त्वया कमलया च समेयिवांसं मातश्चिरं निरविशिन्यजमिन् निजमाधिराज्यं मान्यामनुप्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनिजनेऽप्यभिरक्षणार्थं रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवति यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् गोदे गुणैरपनयन् प्रणतापराधान् भ्रूक्षेप एव तव भोगरसानुकूलः कर्मानुबन्धिफलदानरतस्य भर्तुः स्वातन्त्र्यदुर्वसनमर्मभिधानिदानं रङ्गे तटिद्गुणवतो रमयैव गोदे कृष्णाम्बुधस्य घटितां कृपया सुवृष्ट्या दौर्गत्य दुर्विशविनाशसुधा त्वां सन्तः प्रपद्य शमयन्त्यचिरेण तापान् जातापराधमपि मा मामनुकम्पम्प्यगोदे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्यनिर्भरतया जननीकुमारम् स्तन न वर्धयती दष्ट पोधरा शतमखमीला चारुकहस्ता हस्ता मितांगी सा्रवासल्य सिंधु अलक विस्रग्बिरा कृष्णनाथ विलसतु हृदि गोदा विष्णुचित्तात्मजानः इति विकसितभक्तेरुत्तितां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोदास्तु यः स भवति बहुमान्य श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् इति विकसितभक्तेरुत्तितां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोदास्तु यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः